समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्या शुभांगो लोकसारंगः सुतन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दो रत्ननाभः सुलोचनः अर्को वाजनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महारुदो महागर्तो महाभूतो महानिधि कुमुद कुंदर कुंद पर्जन्य पावनो नीलः अमृताशो मृतवपुष सर्वज्ञ सर्वतोमुखः सुलभ सुव्रत सिद्ध शत्रुजित शत्रुतापनः न्यग्रोदो दुंभरोश्वस्त चानुरांध्र निशुद्धना सहस्राशि सप्तजिह्म सप्तैधा सप्तवाहनः अमूर्तिर्नघो चिन्त्यो भयकृद्भयनाशनः अनुर्बृहत्कृशस्थूलो गृणभृन्नि गृणो महान् अधृतस्वधृतस्वास्त प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमश्रमणक्षामस् सुपर्णो वायुवाहनः धनुर्धनो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रियार्होर प्रियकृत् प्रीतिवर्धनः पुढचं विहाय सदगतिर्ज्योतिस् सुरुचिर्हुतभुक् विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनंतो हुतभुग्भोक्ता सुखदो नैकजो ग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः अनंत सनात सनातन कपिल कपिरप्ययः स्वस्तिद स्वस्तिकृत स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरुद्रकुण्डली चक्री विक्रमऋजितशासनः शब्दातिकः शब्दसः शिशिरः शर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणः क्षमिणां वरः विद्वत्तमो वीतभय पुण्यश्रवण कीर्तना उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवन पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमः पराक्रमः आधारनिलयो धाता पुष्पः सप्रजागरः ऊर्ध्वगः सत्पथाचार प्राण प्रणवपनः प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवस्वस्तरुस्तारस् भूर्भुवस्वस्तरुस्तारस् सविता प्रपितामहः यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहनः यज्ञभृत् यज्ञकृत् यज्ञि यज्ञभुक् यज्ञसाधनः यज्ञान्तकृत् यज्ञ गुह्यम् अन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकी नंदन स्रष्टा क्षितीशः पापनाशनः शंख वृण्य नंदकी चक्री शारंग धन्वा गदाधरः
रथांगपाणिरक्षोभ्यः सर्वप्रहरणायुधः शङ्खभृण्यनन्दकी चक्री शारङ्ग धन्वा गदाधरः रथांगपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ओम नमः इति। जय श्री कृष्ण। ओम विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमां गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वस्तानुर्भूतादिर्नितिरव्ययः सम्भवो भावनो भर्ता प्रभुः प्रभुरेश्वरः स्वयंभुः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो वरप्रभुः विश्वकर्मा मनुस्त्वष्टस्तविष्टस्तविरो ध्रुवः अग्रः शाश्वतः कृष्णो लोहिताक्ष प्रतर्दनः प्रभुतस्त्रिक्कुब्धाम पवित्रं मङ्गलं परम् ईशान्य प्राणद प्राणो ज्येष्ठश्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्ष कृतज्ञकृतिरात्मवान् सुरेशं शरणं शर्म विश्वरेता प्रजाभुवः अहः संवत्सरो व्यालप्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धि सर्वादिरुच्यता वृषा कपिरमेयात्मा सर्वयोगविनश्रुतः वसुर्वसुवना सत्य समात्मा समितिं समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिषुचिश्रवाः अमृत शाश्वतस्तानुर्वरारोहो महातपाः सर्वगः सर्वविद्वानुर्वीक्षसेनो जनार्दनः वेदो वेदविदं व्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्द्रंष्ट चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनप्राशुरमोघ शुचिरुचितः अतीन्द्रः सर्गो धृतात्मा नियमो यमः वेद्यो वेद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाधुतिः अनिर्दर्शवपुः श्रीमान् अमेयात्मा महादिधुः महेश्वासो महेशभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पति मरीचिर्दवणो हंसः सुपर्णो भुजगौतमः हिरण्यनाभः सुतपः पद्मनाभः प्रजापतिः अमृत्युः सर्वदुःखसिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मशनः शास्त्रा विश्रुताता सुरारिः गुरुर्गुरुत्तमो धाम सत्य सत्य पराक्रमः निमिषो निमिष स्पर्धि वाचस्पतिरुदारधीः अग्रनिर्ग्रामणे श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्रसाक्ष सहस्रपात् अवर्तनो निवृत्तात्मा संवृत्त संप्रमर्दनः अहः संवर्तको वह्निरनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदुःख विश्वभुक् विभुः सत्कर्ता सत्कृतिः साधुर्जन्मुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्ट कुच्छुचि सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धि साधनः वृषा हि ऋषभो विष्णुर्वृषपर्वा ऋषोदरः वर्धनो वर्धमानश्च विविक्त श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नेकरूपो बृहद्रूपः शिपिविष्टप्रकाशनः ओजस्तेजो दुतिधर प्रकाशात्मा प्रतापणः रुद्रस्पष्टाक्षरो मन्त्रश्चन्द्राशुर्भास्करद्युति अप्रमे अमृताशुद्धो भानुः सुरेश्वरः औषधै जगतः सेतुः सत्यधर्मपराक्रमः
भूत भव्य भवन्नाथ पवन पावनो नलः कामः कामकृत्कान्तः कामः कामप्रद प्रभु युगाधिकृत युगावर्तो नैकमायो महाशणाः अदृश व्यक्तरूपश्च सहस्रजितनन्तजित् इष्टो विशिष्टशिष्टेश शिखण्डिनौषोरुषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युत प्रतित प्राण प्राणदो वासनानुजः अपान्निधिरनष्टानम् अप्रमत्तः प्रतिष्ठितः स्कंद स्कंदधरो दुर्यो वरुदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेव पुरन्दरः अशोकस्तानरस्तार शूरिशौरिर्जनेश्वरः अनुकूलशतावर्त पद्मपद्मिनिवेक्षण पद्मनाभोरविन्दाक्ष पद्मगर्भशरीरभृत् महीधिरुद्धरुद्धात्मा मोक्षो गरुडध्वज अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः वीक्षरोहितो मार्गो हेतुर्दामोदरः साः महीधरो महाभागो वेगवाणमिताशनः उद्भव शोभनो देव श्रीगर्भ परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गृह व्यवसायो व्यवस्थान संस्थानस्थानदो ध्रुवः परधि परमत्पष्ट तुष्ट पुष्ट सुवेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयाः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुष प्राण प्राणद प्रवणपृथुः हिरण्यगर्भो शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतु सुदर्शन काल परमेष्टि परिग्रहः उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्तानुप्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विन्नस्तविष्टो भुर्धर्मयूपो महामखः नक्षत्रनेमि नक्षत्री क्षमः क्षाम समीहनः महेश यज्ञो युज्यो महेश्यश्च कर्तुस्सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुरतः सुमुखः सुष्म सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सी रत्नगर्भो धनेश्वरः धर्मकृत् धर्मी सदक्षरमक्षरम् अविधाता सहस्राशुर्विधाता कृतलक्षणः गभस्तनेमि सत्त्वस्तः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो मृतपः सोमो पुरुजित्पुरुसप्तमः विनयो जय सत्यसंगो दाश्राः सत्पतापति जीवो विनयता साक्षी मुकुन्दो मितविक्रमः अम्भो निधरणन्तात्मा महोदतिशयोऽन्तकः अजो महारः स्वाभाव्योजिता मित्रप्रबोधनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गकृतान्तकृत् महावराह गोविन्दः सुषेणः कनकागदिः गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदा सांगोजित कृष्णो दृढ संघर्षणोच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनाः भगवान भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गति सप्तमः सुधन्वा खण्ड परशुर्दारुणो द्रविणप्रदः निविसृक् सर्वदृक्व्यासो वाचस्पतिरयो निजः त्रिसामासामगस्साम निर्वाणं भेजनं दिशक् संन्यासपुच्छ संशान्तो निष्ठा शान्तिपरायणम् शुभांग शांतिधर श्रेष्ठा कुमुदः कुमलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियाः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकुच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमतांवरः श्रीधर श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सकीर्ति छिन्न संशयः उद्दीर्न सर्वदिक्चक्षुरनेश शाश्वत स्थिरः शाश्वत उद्दीर्न सर्वदिक्चक्षुरनेश शाश्वत स्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः
अर्चिस्मान्नर्चित कुंभो विशुदाता विशोदना अनिरुद्धोपतिरथ प्रद्युम्नो मितविक्रमः कालनेमि निहावीर शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिया हरिः कामदेव कामपालः कामिकान्तकृतागमः अनिर्दर्शवपुर्विष्णुर्वीरो नन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद् ब्रह्मणो ब्रह्मी ब्राह्मण्यो ब्राह्मणप्रिया महाक्रमो महाकर्मा महातेजा महोरगः महाकर्तुर्महायज्वा महाक्रतृ महायज्वा महा स्तव्य प्रिय स्तोत्र स्तुति स्तोत्रा मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः शूरसेनो यतुश्रेष्ठ सन्निवासस्यामुनः भूतवासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृष्टो दुर्धुरोथा पराजिताः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिशताननः एको सवक्किं यततदपतमुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदिः वीरः ताई तुम्ही म्यूट झालात, 1 मिनिट. झालं दादा बरोबर. परत घ्या ते सुवर्णवर्ण हेमांग. सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरहा विषमशून्यो धृता शिलचलचल अमाणी मानदो मान्य लोकः स्वामी त्रिलोकदृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो ऋषो दुतिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेद विवेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरितविक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारङ्गस्तुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अक्रो वासनशृङ्गी जयन्ति सर्वविजयी सुवर्णबिन्दु रक्षोभ्यः सर्वभागेश्वरेश्वरः महारुदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः अमृताश्मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिशत्रुतापणः न क्रोधो दुम्बरो शत्वश्चाणुरान्ध्रनिषूदनः सहस्राचिर्सप्तजिह्वः सप्तेता सप्तवाहनः अमूर्तिरनगोचिन्त्यो भयकृद्भयनाशनः अनुर्बृहत्कुशस्थूलो गुणभृ निर्गुणो महान् अधृतस्वधृतस्वाक्ष प्राग्वंशो वंशवर्धनः भारभूत्कथितो योगी योगीशः सर्वकामदः अश्रमश्रमणश्रामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्ववान् सात्विकः सत्य सत्यधर्मपरायणः अभिप्राय प्रियार्होर्ह प्रियकृत्प्रीतिवर्धनः विहाय सद्गति ज्योतिः सुकृतविभु रवि विरोचनः सूर्यः सविता रविलोचनः अनन्तो हूतभुक्ता सुखदो नैकजो व्रजः अनर्विन्नः सदा महर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्ति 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 भुक् स्वस्ति दक्षिणः अरद्रः कुण्डली चक्री विक्रम्योर्जितशासनः शब्दातिथः शब्दसः शिशिरः शर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणक्षमिणां वरः विद्वत्तमो भीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृता पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनपर्यवस्थितः
अनंत रूपोऽनंत श्रीर्जितमन्युर्भयापः चतुरश्रो गभीर आत्मा विदिशो व्यादिशो दिशः अनादि भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहास प्रजाग्रहः ऊर्ध्वगः सत्पथाचार प्राणद प्रवणपनः प्रमाणं प्राणनिलयं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिकाः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः भारभूत यज्ञभृत् यज्ञकृत यज्ञी यज्ञभुक् यज्ञसाधना यज्ञात् गुह्य गुह्यमन्नमन्नादेव च आत्मयोनि स्वयं जात आत्मयोनि स्वयं जातो वैखानः सामगायणः देवकीनन्दनः स्रष्टा क्षितिजपापणाशनः शङ्खभ्रून्नन्दकी चक्रे शारङ्ग धन्वा गदाधरः रथाङ्गपाणि रक्षोभ्यः सर्वप्रहरणायुधः शङ्खभ्रून्नन्दकी चक्रे शारङ्ग धन्वा गदाधरः रथाङ्गपाणि रक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ओम नमो इति. जय श्री कृष्ण दादा.